शिक्षापत्री स्वरूपाय श्री स्वामिनारायण भगवते नमः। स्थिता राधा श्रीश्च यस्यास्ति वक्षसि वृन्दावनविहारं तं श्रीकृष्णं हृदि चिन्तये। लिखामि सहजानन्द स्वामी सर्वान् निजाश्रितान् नानादेशस्थितान् शिक्षापत्रीं वृत्तालयस्थितः। भ्रातृ रामप्रतापेच्छा रामयोर्धर्मजन्मनोः यावयोध्या प्रसादाख्य रघुवीराभिधौ सुतौ। मुकुन्दानन्दमुख्याश्च नैष्ठिका ब्रह्मचारिणः गृहस्थाश्च मया राम भट्टाद्याये मदाश्रयाः। सधवा विधवा योषा याश्च मच्छिष्यतां गताः मुक्तानन्दादयो ये स्युः साधवश्चाखिला अपि। स्वधर्मरक्षिकामेतैः सर्वैर्वाच्या सदाशिषः श्रीमन्नारायणस्मृत्या सहिताः शास्त्रसम्मताः। एकाग्रेणैव मनसा पत्रीलेखः सहेतुकः अवधार्योऽयमखिलैः सर्वजीवहितावहः। ये पालयन्ति मनुजाः सच्छास्त्रप्रतिपादितान् सदाचारान् सदा तेऽत्र परत्र च महासुखाः। तानुल्लङ्घ्यात्र वर्तन्ते ये तु स्वैरं कुबुद्धयः त इहामुत्र च महल् लभन्ते कष्टमेव हि। अतो भवद्भिर्मच्छिष्यैः सावधानतयाखिलैः इत्यैतामनुसृत्यैव वर्तितव्यं निरन्तरम्। कस्यापि प्राणिनो हिंसा नैव कार्यात्र मामकैः। सूक्ष्मयूकामत्कुणादेरपि बुद्ध्या कदाचन। देवता पितृयागार्थमप्यजादेश्च हिंसनम् न कर्तव्यमहिंसैव धर्मः प्रोक्तोऽस्ति यन्महान्। स्त्रिया धनस्य वा प्राप्त्यै साम्राज्यस्य च वा क्वचित् मनुष्यस्य तु कस्यापि हिंसा कार्या न सर्वथा। आत्मघातस्तु तीर्थेऽपि न कर्तव्यश्च न क्रुधा। अयोग्याचरणात् क्वापि न विशोर्बन्धनादिना। न भक्ष्यं सर्वथा मांसं यज्ञशिष्टमपि क्वचित्। न पेयं च सुरामद्यमपि देव निवेदितम्। अकार्याचरणे क्वापि जाते स्वस्य परस्य वा। अङ्गच्छेदो न कर्तव्यः शस्त्राद्यैश्च क्रुधापि वा। स्तेन कर्म न कर्तव्यं धर्मार्थमपि केनचित्।
तत्स्वामि काष्ठपुष्पादि न ग्राह्यन्तदनाज्ञया व्यभिचारो न कर्तव्यः पुंभिः स्त्रीभिश्च मांश्रितैः यूतादिव्यसनं त्याज्यं नाद्यं भङ्गादिमादकम् अग्राह्यान्नेन पक्वं यत् अन्नं तदुदकं च न जगन्नाथपुरोऽन्यत्र ग्राह्यं कृष्णप्रसाद्यपि मिथ्यापवादः कस्मिंश्चित् अपि स्वार्थस्य सिद्धये नारोप्यो नापशब्दाश्च भाषणीयाः कदाचन देवतातीर्थविप्राणां साध्वीनां च सतामपि वेदानां च न कर्तव्या निन्दाश्रव्या न च क्वचित् देवतायै भवेद्यस्यै सुरामांसनिवेदनं यत्पुरोजादिहिंसा च न भक्ष्यं तन्निवेदितम् दृष्ट्वा शिवालयादीनि देवागाराणि वर्त्मनि प्रणम्यतानि तद्देव दर्शनं कार्यमादरात् स्ववर्णाश्रमधर्मो यः सहातव्यो न केनचित् परधर्मो न चाचर्यो न च पाखण्डकल्पितः कृष्णभक्ते स्वधर्माद्वा पतनं यस्य वाक्यतः स्यात्तन्मुखान् वैश्रव्याः कथावार्ताश्च वा प्रभो स्वपरद्रोहजननं सत्यं भाष्यं न कर्हिचित् कृतघ्नसङ्गस्त्यक्तव्यो लुञ्जाग्राह्या न कस्यचित् शौरपाभिभ्यसनिनां सङ्गः पाखण्डिनां तथा कामिनां च न कर्तव्यो जनवञ्चनकर्मणाम् भक्तिं वा ज्ञानमालम्ब्य स्त्रीद्रव्यरसलोलुभाः पापे प्रवर्तमानः स्युः कार्यस्तेषां न सङ्गमः कृष्णकृष्णावताराणां खण्डनं यत्र युक्तिभिः कृतं स्यात्तानि शास्त्राणि न मान्यानि कदाचन अगालितं न पातव्यं पानीयं च पयस्तथा स्नानादिनैव कर्तव्यं सूक्ष्मजन्तुमयाम्भसा यदौषधं च सुरया सम्पृक्तं पललेन वा अज्ञातवृत्तवैद्येन दत्तं चाद्यन्न तत्क्वचित् स्थानेषु लोकशास्त्राभ्यां निषिद्धेषु कदाचन मलमूत्रोत्सर्जनं च न कार्यं जीवनं तथा अद्वारेण न निर्गम्यं प्रवेष्टव्यं न तेन च स्थाने सस्वामिके वासः कायो पृष्ट्वा न तत्पतिम् ज्ञानवार्ता श्रुतिर्नार्या मुखात् कार्या न पूरुषैः न विवादः स्त्रिया कार्यो न राज्ञा न च तज्जनैः अपमानो न कर्तव्यो
गुरूणां च वरीयसा लोके प्रतिष्ठितानां च विदुषां शस्त्रधारिणाम् कार्यं न सहसा किञ्चित् कार्यो धर्मस्तु सत्वरम् पाठनीयाधीतविद्या कार्यः सङ्गोऽन्वहं सताम् गुरुदेवनृपेक्षार्थं न गम्यं रिक्तपाणिभिः विश्वासघातो नो कार्यः स्वश्लाघा स्वमुखेन च यस्मिन् परिहितेऽपि स्युर्दृश्यान्यङ्गानि चात्मनः तद्दृश्यं वसनं नैव परिधार्यं मदाश्रितैः धर्मेण रहिता कृष्ण भक्तिः कार्या न सर्वथा निन्दाभयान्नैव त्याज्यं श्रीकृष्णसेवनम् उत्सवाहेषु नित्यं च कृष्णमन्दिरमागतैः कुन्तिः स्पृश्यानवनितास्तत्र ताभिश्च पूरुषाः कृष्णदीक्षां गुरोः प्राप्तैस्तुलसीमालिके गले धार्ये नित्यं चोर्ध्वपुण्ड्रं ललाटादौ द्विजातिभिः तत्तु गोपीचन्दनेन चन्दनेनाथवा हरेः कार्यं पूजावशिष्टेन केसरादियुतेन च तन्मध्य एव कर्तव्यः पुण्ड्रद्रव्येण चन्द्रकः कुङ्कुमेनाथवा वृत्तो राधालक्ष्मीप्रसादिना सच्छूद्रा कृष्णभक्ताये तैस्तु मालोर्ध्वपुण्ड्रके द्विजातिवद्धारणीये निजधर्मेषु संस्थितैः भक्तैस्तदितरैर्माले चन्दनादिन्धनोद्भवे धार्ये कण्ठे ललाटेऽथ कार्यः केवलचन्द्रकः त्रिपुण्ड्ररुद्राक्षधृतिर्येषां स्यात् सकुलागता तैस्तु विप्रादिभिः क्वापि न त्याज्या सा मदाश्रितैः ऐकात्म्यमेव विज्ञेयं नारायणमहेशयोः उभयोर्ब्रह्मरूपेण वेदेषु प्रतिपादनात् शास्त्रोक्त आपद्धर्मो यः सत्कल्पापदिकर्हिचित् मदाश्रितैर्मुख्यतया ग्रहीतव्यो न मानवैः प्रत्यहं तु प्रबोद्धव्यं पूर्वमेवोदयाद्रवेः विधाय कृष्णस्मरणं कार्यः शौचविधिस्ततः उपविश्यैव चैकत्र कर्तव्यं दन्तधावनं स्नात्वा शुच्यम्बुनाधौ ते परिधार्ये च वाससि उपविश्य ततः शुद्ध आसने शुचिभूतले असङ्कीर्ण उपस्पृश्यं प्राङ्मुखं वोत्तरामुखम् कर्तव्यमूर्ध्वपुण्ड्रं च पुंभिरेव सचन्द्रकम् कार्यः सधवनारीभिर्भाले कुङ्कुमचन्द्रकः
परं वा चन्द्रको भाले न कार्योऽमृतनाथया मनसा पूजनं कार्यं ततः कृष्णस्य चाखिलैः प्रणम्य राधा कृष्णस्य लेख्यार्चां ततादरात् शक्त्या जपित्वा तन्मन्त्रं कर्तव्यं व्यावहारिकम् ये त्वम्बरीषवद्भक्ताः स्युरिहात्मनिवेदिनः नैश्च मानसपूजान्तं कार्यमुक्तक्रमेण वै शैलीवाधातुजा मूर्तिः शालग्रामोर्च्य एव तैः द्रव्यैर्यथा तैः कृष्णस्य जप्योथाष्टाक्षरो मनुः स्तोत्रादेरथ कृष्णस्य पाठकार्यस्वशक्तितः तथा नदीतगीर्वाणैः कार्यं तन्नाम कीर्तनम् हरेर्विधाय नैवेद्यं भोज्यं प्रासादिकं ततः कृष्णसेवा परैः प्रीत्या भवितव्यं च तैः सदा प्रोक्तास्ते निर्गुणा भक्ता निर्गुणस्य हरेर्यतः बन्धात् तत्क्रिया सर्वा भवन्त्येव हि निर्गुणाः भक्तैरेतैस्तु कृष्णाय नर्पितं वार्यपि क्वचित् न पेयं नैव भक्ष्यं च पत्रकन्दफलाद्यपि सर्वैरशक्तौ वार्धक्यात् गरीयस्यापदाथवा भक्ताय कृष्णमन्यस्मै दत्त्वा वृत्यं यथा बलम् आचार्येणैव दत्तं यत् यच्च तेन प्रतिष्ठितं कृष्णस्वरूपं तत्सेव्यं वन्द्यमेवेतरत्तु यत् भगवन्मन्दिरं सर्वैः सायं गन्तव्यमन्वहम् नामसङ्कीर्तनं कार्यं तत्रोच्चैरादिकापते कार्यास्तस्य कथावार्ताः श्रव्याश्च परमादरात् वादित्रसहितं कार्यं कृष्णकीर्तनमुत्सवे यहं कार्यमित्थं हि सर्वैरपि मदाश्रितैः संस्कृतप्राकृतग्रन्था व्यासश्चापि यथामति यादृशैर्यो गुणैर्युक्तस्तादृशे स तु कर्मणि योजनीयो विचार्यैव नान्यथा तु कदाचन नवस्त्रादिभिः सर्वे स्वकीयाः परिचारकाः सम्भावनीयाः सततं यथा योग्यं यथा धनम् यादृग्गुणो यः पुरुषस्तादृशा वचनेन सह देशकालानुसारेण भाषणीयो न चान्यथा गुरुभूपालवशिष्ठ त्यागिविद्वत्तपस्विनां अभ्युत्थानादिना कार्यः सन्मानो विनयान्वितैः नोरौ कृत्वा पादमेकं गुरुदेवनृपान्तिके उपवेश्यं सभायां च जानुभूत्वा नवाससा
स्वादो नैव कर्तव्यः स्वाचार्येण सह क्वचित् जो न धनवस्त्राद्यैः यथा शक्ति स चाखिलैः तमायान्तं निशम्याशु प्रत्युद्गन्तव्यमादरात् तस्मिन् यात्यनुगम्यं च ग्रामान्तावधिमच्छ्रितैः अपि भूरि फलं कर्म धर्मापेतं भवेद्यदि आचर्यं तर्हि तन्नैव धर्मः सर्वार्थदोस्तिः पूर्वैर्महद्भिरपि यत् अधर्माचरणं क्वचित् कृतं स्यात् तत्तु न ग्राह्यं ग्राह्यो धर्मस्तु तत्कृतः गुह्यवार्ता तु कस्यापि प्रकाश्या नैव कुत्रचित् समदृष्ट्या न कार्यश्च यथार्हाचाव्यतिक्रमः विशेषनियमो धार्यश्चातुर्मास्येऽखिलैरपि एकस्मिन् श्रावणे मासि सत्त्वशक्तैस्तु मानवैः विष्णुः कथाया श्रवणं वाचनं गुणकीर्तनं महापूजा मन्त्रजपः स्तोत्रपाठः प्रदक्षिणाः साष्टाङ्गप्रणतिश्चेति नियमा उत्तमामताः एतेष्वेकतमो भक्त्या धारणीयो विशेषतः एकादशीनां सर्वासां कर्तव्यं व्रतमादरात् कृष्णजन्मदिनानां च शिवरात्रेश्च सोत्सवम् उपवासदिने त्याज्या दिवानिद्रा प्रयत्नतः उपवासस्तया नश्ये मैथुनेनेव यन्नृणाम् सर्ववैष्णवराजश्री वल्लभाचार्यनन्दनः श्रीविठ्ठलेशः कृतवान् यं व्रतोत्सवनिर्णयम् कार्यास्तमनुसृत्यैव सर्व एव व्रतोत्सवाः सेवारीतिश्च कृष्णस्य ग्राह्या तदुदितैव हि कर्तव्या द्वारिका मुख्य तीर्थयात्रा यथाविधि सर्वैरपि यथाशक्ति भाव्यं दीनेषु वत्सलैः विष्णुः शिवो गणपतिः पार्वती च दिवाकरः एताः पूज्यतया मान्या देवता पञ्चमामकैः भूताद्युपद्रवे क्वापि वर्मनारायणात्मकं जप्यं च हनुमन्मन्त्रो जप्यो नक्षत्रदैवतः रवेरिन्दोश्चोपरागे जायमाने पराक्रियाः हित्वा शुचिभिः सर्वैः कार्यः कृष्णमनोर्जपः जातायामथ तन्मुक्तौ कृत्वा स्नानं सचेलकं देयं दानं गृहीजनैः शक्त्यान्यैस्त्वर्च्य ईश्वरः जन्मा शौचं मृता शौचं स्वसम्बन्धानुसारतः पालनीयं यथा शास्त्रं चातुर्वर्ण्यजनैर्मम भाव्यं शमदमक्षान्ति
सन्तोषादिगुणान्वितैः ब्राह्मणैः शौर्यधैर्यादि गुणोपेतैश्च बाहुजैः वैश्यैश्च कृषिवाणिज्य कुसीद मुखवृत्तिभिः भवितव्यं तथा शूद्रैर्द्विजसेवादिवृत्तिभिः संस्काराश्चान्निकं श्राद्धं यथा कालं यथा धनम् स्वस्वगृह्यानुसारेण कर्तव्यं च द्विजन्मभिः अज्ञानाज्ञानतो वापि कुर्वालघुपातकम् वापि स्यात् तर्हि तत्प्रायश्चित्तं कार्यं स्वशक्तितः वेदाश्च व्याससूत्राणि श्रीमद्भागवताभिधम् पुराणं भारते तु श्रीविष्णोर्नाम सहस्रकम् तथा श्रीभगवद्गीता नीतिश्च विदुरोदिता श्रीवासुदेवमाहात्म्यं स्कान्दवैष्णवखण्डकम् धर्मशास्त्रान्तर्गता च याज्ञवल्क्यऋषेः स्मृतिः तान्यष्टममिष्टानि सच्छास्त्राणि भवन्ति स्वहितेच्छुभिरेतानि मच्छिष्यैः सकलैरपि श्रोतव्यान्यथ पाठ्यानि कथनीयानि च द्विजैः तत्राचारव्यवहृति निष्कृतानां च निर्णये ग्राह्यामिताक्षरोपेता याज्ञवल्क्यस्य तु स्मृतिः श्रीमद्भागवतस्येषु स्कन्धौ दशमपञ्चमौ सर्वाधिकतया ज्ञेयौ कृष्णमाहात्म्यबुद्धये दशमः पञ्चमः स्कन्धौ याज्ञवल्क्यस्य च स्मृतिः शास्त्रं योगशास्त्रं धर्मशास्त्रं क्रमेण मे शारीरकाणां भगवद्गीतायाश्चावगम्यताम् रामानुजाचार्यकृतं भाष्यमाध्यात्मिकं मम एतेषु यानि वाक्यानि श्रीकृष्णस्य वृषस्य च अत्युत्कर्षपराणि स्युस्तथा भक्तिविरागयो मन्तव्यानि प्रधानानि तान्येवेतरवाक्यतः धर्मेण सहिता कृष्ण भक्तिः कार्येति तत्र धर्मो ज्ञेयः सदाचारः श्रुतिस्मृत्युपपादितः माहात्म्यज्ञानयुक्भूरि स्नेहो भक्तिश्च माधवे वैराग्यं ज्ञेयमप्रीतिः श्रीकृष्णेतरवस्तुषु ज्ञानं च जीवमायेष रूपाणां सुष्ठुवेदनम् सूक्ष्मचिद्रूपो ज्ञाता व्याप्याखिलां तनुं ज्ञानशक्त्या स्थितो जीवो ज्ञेयोच्छेद्यादिलक्षणः त्रिगुणात्मा तमः कृष्ण शक्तिर्देहतदीययोः जीवस्य चाहं ममता
हेतुर्मायावगम्यताम् हृदये जीववज्जीवे योऽन्तर्यामितया स्थितः ध्येयः स्वतन्त्र ईशोऽसौ सर्वकर्म फलप्रदः स श्रीकृष्णः परं ब्रह्म भगवान् पुरुषोत्तमः उपास्य इष्टदेवो नः सर्वाविर्भावकारणम् स राधया युतो ज्ञेयो राधाकृष्ण इति प्रभुः रुक्मिण्यारमयोपेतो लक्ष्मीनारायणः सहि ज्ञेयोऽर्जुनेन युक्तोऽसौ नरनारायणाभिधः बलभद्रादियोगेन तत्तन्नामोच्यते स च एते राधादयो भक्तास्तस्य स्युः पार्श्वतः क्वचित् क्वचित्तदङ्गेति स्नेहात् स तु ज्ञेयस्तदैकलः अतश्चास्य स्वरूपेषु भेदो ज्ञेयो न सर्वथा चतुरादिभुजत्वं तु द्विबाहोस्तस्य चैच्छिकम् तस्यैव सर्वथा भक्तिः कर्तव्या मनुजैर्भुवि श्रेयसकरं किञ्चित् ततोऽन्यन्नेति दृश्यता गुणिनां गुणवत्ताया ज्ञेयं ह्येतत् परं फलम् कृष्णे भक्तिश्च सत्सङ्गोऽन्यथायार्विविधोऽप्यदः कृष्णस्तदवताराश्च ध्येयास्तत्प्रतिमापि च न तु जीवानुदेवाद्या भक्ता ब्रह्मविदोऽपि च निजात्मानं ब्रह्मरूपं देहत्रयविलक्षणम् विभाव्य तेन कर्तव्या भक्तिः कृष्णस्य सर्वदा श्रव्यः श्रीमद्भागवत दशमस्कन्ध आदरात् प्रत्यहं वासकृद्वर्षे वर्षे वाच्योऽथ पण्डितैः कारणीया पुरश्चर्या पुण्यस्थानेस्य शक्तितः विष्णुनामसहस्रादेश्चापि कार्येप्सितः प्रदा दैव्यामापदि कष्टायां मानुष्यां वा गदादिषु यथा स्वपररक्षा स्यात् तथा वृत्यं न चान्यथा देशकालवयोवित्त जातिशक्त्यनुसारतः आचारो व्यवहारश्च निष्कृतं चावधार्यताम् मतं विशिष्टाद्वैतं मे गोलोकोधाम चेप्सितं तत्र ब्रह्मात्मना कृष्ण सेवामुक्तिश्च गम्यता एते साधारणा धर्मा पुंसां स्त्रीणां च सर्वतः मदाश्रितानां कथिता विशेषानथ कीर्तये मज्येष्ठावरजभ्रातृ सुताभ्यां तु कदाचन स्वासन्नसम्बन्धहीना नोपदेश्या हि योषितः न स्प्रष्टव्याश्च ताः क्वापि भाषणीयाश्च तानहि
क्रौर्यं कार्यं न कस्मिंश्चिन् न्यासो रक्ष्यो न कस्यचित् प्रतिभूत्वं न कस्यापि कार्यं च व्यावहारिके भिक्षया पदतिक्रम्य न तु कार्यमृणं क्वचित् स्वशिष्यार्पितधान्यस्य कर्तव्यो विक्रयो न च जीर्णं दत्त्वा नवीनं तु ग्राह्यं तन्नैष विक्रयः भाद्रशुक्लचतुर्थ्यां च कार्यं विघ्नेशपूजनम् इशकृष्णचतुर्दश्यां कार्यार्चा च हनूमतः मदाश्रितानां सर्वेषां धर्मरक्षणहेतवे गुरुत्वे स्थापिताभ्यां च ताभ्यां दीक्ष्यामो मुमुक्षवः यथाधिकारं संस्थाप्याः स्वे स्वे धर्मे निजाश्रिताः मान्याः सन्तश्च कर्तव्यः सच्छास्त्राभ्यास आदरात् मया प्रतिष्ठापितानां मन्दिरेषु महत्सु च लक्ष्मीनारायणादीनां सेवाकार्या यथाविधि भगवन्मन्दिरं प्राप्तो योन्नार्थी कोऽपि मानवः आदरात् स तु सम्भाव्यो दानेनान्नस्य शक्तितः संस्थाप्य विप्रं विद्वांसं पाठशालां विधाप्य च प्रवर्तनीया सद्विद्या भुवि यत् सुकृतं महत् अथैतयोस्तु भार्याभ्याम् आज्ञया पत्युरात्मनः कृष्णमन्त्रोपदेशश्च कर्तव्यः स्त्रीभ्य एव हि स्वासन्नसम्बन्धहीना नरास्ताभ्यां तु कर्हिचित् न स्पृष्टव्या न भाष्याश्च तेभ्यो दर्श्यं मुखं न च भाख्याश्रमिणो ये स्युः पुरुषा मदुपाश्रिताः सन्नसम्बन्धहीना न स्पृश्या विधवाश्च तैः मात्रा स्वस्रा दुहित्रा वा विजने तु वयस्थया अनापदि न तैः स्थेयं कार्यं दानं न योषितः प्रसङ्गोऽप्यवहारेण यस्याः केनापि भूपतेः तस्याः स्त्रियाः कार्यः प्रसङ्गो नैव सर्वथा अन्नाद्यैः शक्तितोऽभ्यर्च्यो यतिथिस्तैर्गृहागतः दैवं पित्र्यं यथाशक्ति कर्तव्यं च यथोचितम् यावज्जीवं च शुश्रूषा कार्या मातुः पितुर्गुरोः तस्य मनुष्यस्य यथाशक्ति च मामकैः यथाशक्त्युद्यमः कार्यो निजवर्णाश्रमोचितः दुष्कच्छेदो न कर्तव्यो वृषस्य कृषिवृत्तिभिः यथाशक्ति यथा कालं सङ्ग्रहो न धनस्य तैः यावद्व्ययं च कर्तव्यः पशुमद्भिस्तृणस्य च गवादीनां पशूनां च
तृणतो यादिभिर्यदि सम्भावनं भवेत् स्वेन रक्ष्यास्ते तर्हि नान्यथा। ससाक्ष्यमन्तरालेखं पुत्रमित्रादिनापि च वित्तदानदानाभ्यां व्यवहार्यं न कर्हिचित्। कार्ये वैवाहिके स्वस्यान्यस्य वार्प्यधनस्य तु भाषाबन्धो न कर्तव्यः ससाक्ष्यं लेखमन्तरा। आयद्रव्यानुसारेण व्ययः कार्यो हि सर्वदा अन्यथा तु महद्दुःखं भवेदित्यवधार्यताम्। द्रव्यस्यायो भवेद्यावान् व्ययो वाप्यावहारिके तौ संस्मृत्य स्वयं लेख्यौ स्वक्षरैः प्रतिवासरम्। जवृत्युद्यमप्राप्त धनधान्यादिकश्च तैः अर्प्यो दशांशकृष्णाय विंशंशस्त्विह दुर्बलैः। एकादशीमुखानां च व्रतानां निजशक्तितः उद्यापनं यथाशास्त्रं कर्तव्यं चिन्तितार्थदम्। कर्तव्यं कारणीयं वा श्रावणे मासि सर्वथा बिल्वपत्रादिभिः प्रीत्या श्रीमहादेवपूजनम्। स्वाचार्यान्नरुणं ग्राह्यं श्रीकृष्णस्य च मन्दिरात् ताभ्यां स्वव्यवहारार्थं पात्रभूषांशुकादि च। श्रीकृष्णगुरुसाधूनां दर्शनार्थं गतौ पथि तत्स्थानेषु च न ग्राह्यं परान्नं निजपुण्यहृत्। प्रतिज्ञातं धनं देयं यत् स्यात् तत्कर्मकारिणे न गोप्यमृणशुद्ध्यादि व्यवहार्यं न दुर्जनैः। दुष्कालस्य रिपूणां वा नृपस्योपद्रवेण वा चाधनप्राणनाशः प्राप्तः स्याद्यत्र सर्वथा। मूलदेशोऽपि सस्वेषां सत्य एव विचक्षणैः याज्यो मदाश्रितैः स्तेयं गत्वा देशान्तरं सुखम्। आढ्यैस्तु गृहिभिः कार्या अहिंसा वैष्णवामखाः तीर्थेषु पर्वसु तथा पूज्या विप्राश्च साधवः। महोत्सवा भगवतः कर्तव्या मन्दिरेषु तैः देयानि पात्रविप्रेभ्यो दानानि विविधानि च। मदाश्रितैर्नृपैर्धर्म शास्त्रमाश्रित्य चाखिलाः प्रजाः स्वपुत्रवत्पाल्या धर्मः स्थाप्यो धरातले। राज्याङ्गोपाय षड्वर्गा ज्ञेयास्तीर्थानि चाञ्जसा व्यवहारविदः सभ्या दण्ड्या दण्ड्याश्च लक्षणैः। सभर्तृकाभिर्नारीभिः सेव्यः स्वपतिरीशवत्। अन्धो रोगी दरिद्रो वा षण्ढो वाच्यं न दुर्वचः। रूपयौवनयुक्तस्य गुणिनोऽन्यनरस्य तु
संगो नैव कर्तव्यस्ताभिः साहजिकोऽपि च नरेक्ष्यनाभ्यूरुकुचा उत्तरीयाचनो भवेत् साध्वी स्त्री न च भण्डेक्षा न निर्लज्जादिसङ्गिनी भूषासदं शुकधृतिः परगेहोपवेशनं त्याज्यं हास्यादि च स्त्रीभिः पत्यौ देशान्तरं गते विधवाभिस्तु योषाभिः सेव्यः पतिधिया हरिः आख्यायां पितृपुत्रादेर्वृत्यं स्वातन्त्र्यतो न तु स्वासन्नसम्बन्धहीना नरः स्पृश्या न कर्हिचित् तरुणैस्तैश्च तारुण्ये भाष्यं नावश्यकं विना स्तनन्धयस्य नुः स्पर्शे न दोषोऽस्ति पशोरिव आवश्यके च वृद्धस्य स्पर्शे तेन च भाषणे विद्यानासन्नसम्बन्धात् ताभिः पाठ्या न कापि नुः गतोपवासैः कर्तव्यो मुहुर्देहदमस्तथा धनं च धर्मकार्येऽपि स्वनिर्वाहोपयोगि यत् देयं ताभिर्न तत्त्वापि देयं चेदधिकं तदा कार्यश्च सकृदाहारस्ताभिः स्वापस्तु भूतले मैथुनासक्तयोर्वीक्षा क्वापि कार्या न देहिनो वेषो न धार्यस्ताभिश्च सुवासिन्या स्त्रियास्तथा न्यासिन्या वीतरागाया विकृतश्च न कर्हिचित् संगो न गर्भपातिन्याः स्पर्शः कार्यश्च योषितः शृङ्गारवार्ताननृणां कार्यः श्रव्या न वै क्वचित् निजसम्बन्धिभिरपि तारुण्ये तरुणैर्नरैः साकं रहसि न स्थेयं ताभिरापदमन्तरा न होलाखेलनं कार्यं न भूषादेश्च धारणं न धातुसूत्रयुक्सूक्ष्म वस्त्रादेरपि कर्हिचित् सधवा विधवाभिश्च न स्नातव्यं निरम्बरम् स्वरजो दर्शनं स्त्रीभिर्गोपनीयं न सर्वथा मनुष्यं चांशुकादीनि नारी क्वापि रजस्वला दिनत्रयं स्पृशेन्नैव स्नात्वा तुर्येः निसास्पृशेत् नैष्ठिकव्रतवन्तो ये वर्णिनो मदुपाश्रयाः स्पृश्या न स्त्रियो भाष्या न च वीक्ष्याश्च ताधिया तासां वार्ता न कर्तव्या न श्रव्याश्च कदाचन तत्पादचारस्थानेषु न च स्नानादिकाः क्रियाः देवता प्रतिमां हित्वा लेख्या काष्ठादि चापि वा न योषित् प्रतिमा स्पृश्या न वीक्षा बुद्धिपूर्वकम् न स्त्री प्रतिकृतिः कार्या
न स्पृश्यं योषितोऽंशुकम् न वीक्ष्यं मैथुनपरं प्राणिमात्रं च तैर्धिया न स्पृश्यो नेक्षणीयश्च नारीवेषधरः पुमान् कार्यं स्त्रीसमुद्दिश्य भगवद्गुणकीर्तनम् ब्रह्मचर्यव्रतत्याग परं वाक्यं गुरोरपि तैर्नमान्यं सदा स्थेयं धीरैस्तुष्टैरमानिभिः स्वातिनैकट्यमायान्ति प्रसभं वनिता तु या निवारणीया सा भाष्य तिरस्कृत्यापि वाद्रुतम् प्राणापत्युपपन्नायां स्त्रीणां स्वेषां च वाक्वचित् तदा स्पृष्ट्वापि तत्रक्षा कार्या सम्भाष्यताश्च वा तैलाभ्यङ्गो न कर्तव्यो न धार्यं चायुधं तथा देशो न विकृतो धार्यो जेतव्यारसना च तैः परिवेषणकर्त्री स्यात् यत्र स्त्री विप्रवेश्मनि न गम्यं तत्र भिक्षार्थं गन्तव्यमितरत्र तु यासो वेदशास्त्राणां कार्यश्च गुरुसेवनं वर्ज्यः स्त्रीणामिव स्त्रैण पुंसां सङ्गश्च तैः सदा चर्मवारिन वैपेयं जात्या विप्रेण केनचित् पलाण्डुलशुनाद्यं च तेन भक्ष्यं न सर्वथा स्नानं सन्ध्यां च गायत्री जपं श्रीविष्णुपूजनम् अकृत्वा वैश्वदेवं च कर्तव्यं नैव भोजनम् साधवो येथ तैः सर्वैर्नैष्ठिकब्रह्मचारिवत् स्त्रीस्त्रैणसङ्गादिवर्ज्यं चेतव्याश्चान्तरारयः सर्वेन्द्रियाणि जेयानि रसना तु विशेषतः द्रव्यसङ्ग्रहः कार्यः कारणीयो न केनचित् न्यासो रक्ष्यो न कस्यापि धैर्यं त्याज्यं न कर्हिचित् न प्रवेशयितव्या च स्वावासे स्त्री कदाचन न च सङ्घं विना रात्रौ चलितव्यमनापदि एकाकिभिर्न गन्तव्यं तथा क्वापि विना पदम् अनर्घ्यं चित्रितं वासः कुसुम्भाद्यैश्च रञ्जितम् न धार्यं च महावस्त्रं प्राप्तमन्येच्छयापि तत् भिक्षां सभां विना नैव गन्तव्यं गृहिणो गृहम् व्यर्थः कालो न नेतव्यो भक्तिं भगवतो विना पुमानेव भवेद्यत्र पक्वान्न परिवेषणः ईक्षणादि भवेन्नैव यत्र स्त्रीणां च सर्वथा तत्र गृहि गृहे भोक्तुं गन्तव्यं साधुभिर्मम अन्यथा मान्नमर्थित्वा पाकः
कार्यः स्वयं च तैः आर्षभो भरतः पूर्वं जडविप्रो यथा भुवि अवर्ततात्र परमा हंसैर्वृत्यं तथैव तैः वर्णिभिः साधुभिश्चैतैर्वर्जनीयं प्रयत्नतः ताम्बूलस्याहिफेनस्य तमालादेश्च भक्षणम् संस्कारेषु न भोक्तव्यं गर्भाधानमुखेषु तैः प्रेतश्राद्धेषु सर्वेषु श्राद्धे च द्वादशाहिके दिवा स्वापो न कर्तव्यो रोगाद्यापदमन्तरा ग्राम्यवार्ता न कार्या च न श्रव्या बुद्धिपूर्वकम् स्वप्यं न तैश्च खट्वायां विना रोगादिमापदम् निश्चद्मवर्तितव्यं च साधूनामग्रतः सदा गालिदानं ताडनं च कृतं कुमतिभिर्जनैः क्षन्तव्यमेव सर्वेषां चिन्तनीयं हितं च तैः दूतकर्म न कर्तव्यं पैशुनं चारकर्म च देहे हन्ता च ममता न कार्या स्वजनादिषु इति संक्षेपतो धर्माः सर्वेषां लिखिता मया साम्प्रदायिकग्रन्थेभ्यो ज्ञेय एषां तु विस्तरः सच्छास्त्राणां समुद्धृत्य सर्वेषां सारमात्मनां पत्रीयं लिखिता नॄणाम् अभीष्टफलदायिनी इमामेव ततो नित्यम् अनुसृत्य ममाश्रितैः यतात्मभिर्वर्तितव्यं न तु स्वैरं कदाचन वर्तिष्यन्ते य इत्थं हि पुरुषा योषितस्तथा ते धर्मादिचतुर्वर्ग सिद्धिं प्राप्स्यन्ति निश्चितम् इत्थं य आचरिष्यन्ति ते त्वस्मत्सम्प्रदायतः बहिर्भूता इति ज्ञेयं स्त्रीपुंसैः साम्प्रदायिकैः शिक्षापत्र्या प्रतिदिनं पाठोऽस्यामदुपाश्रितैः कर्तव्यो नक्षरज्ञैस्तु श्रवणं कार्यमादरात् वक्त्रभावे तु पूजैव कार्यास्याः प्रतिवासरं मद्रूपमिति मद्वाणी मान्येयं परमादरात् युक्ताय सम्पदा दैव्या दातव्येयं तु पत्रिका आसुर्या सम्पदाढ्याय पुंसे देया न कर्हिचित् विक्रमार्कशकस्याब्दे नेत्राष्टवसु भूमिते वसन्ताद्यदिने शिक्षा पत्रीयं लिखिता शुभा निजाश्रितानां सकलार्तिहन्ता सधर्मभक्तेरवनं विधाता दाता सुखानां
मनसेप्सिताना तनोतु कृष्णोऽखिलमङ्गलं नः तनोतु कृष्णोऽखिलमङ्गलं नः। इति श्रीसहजानन्दस्वामी लिखिता शिक्षापत्री समाप्ता। श्री शिक्षापत्री ग्रंथराजनी जय। श्री स्वामिनारायण भगवाननी जय। श्री हरि कृष्ण महाराजनी जय। श्री राधा कृष्ण देवनी जय। श्री नर नारायण देवनी जय। श्री लक्ष्मी नारायण देवनी जय। सर्वोपरि श्री घनश्याम महाराजनी जय।